ऊर्जा साक्षरता प्रशिक्षणस्य द्वितीय मॉड्यूल इत्यत्र स्वागतम्। अस्मिन् मॉड्यूल मध्ये वयम् ऊर्जा कुतः आगच्छति इति ज्ञातुं प्रयतामहे किल। अतः ऊर्जा कुतः आगच्छति इत्येतत् विचारं स्थिरं कुर्मः। प्रथमं पृच्छामि यत् ऊर्जा कुतः आगच्छति इति भवतः किं मतं? किं भवतः समीपस्थनगरात् आगच्छति, समीपस्थराज्यात् आगच्छति, किम् अन्यस्मात् देशात् आगच्छति, किं भवन्तः किमपि जानन्ति? वयं तस्य अवलोकनं कर्तुं प्रयतामहे। साधु वयम् ऊर्जायाः उपयोगं बहुधा कुर्मः। ऊर्जायाः बहवः स्रोताः अपि सन्ति येषाम् उपयोगं वयम् अस्माकं दैनन्दिनजीवने कुर्मः। एते के स्रोताः सन्ति? प्रथमं वयं यत् महत्त्वपूर्णम् ऊर्जां प्रतिदिनम् उपभोगं कुर्मः तत् तैलात् अथवा असंस्कृततैलात् आगच्छति यत् वयं सामान्यतया जानीमः। पेट्रोल् डीजल् इत्यनयोः वयं बहु ऊर्जायाः उपयोगं कुर्मः। अंगारात् अपि बहु ऊर्जा आगच्छति। भवन्तः जानन्ति वयं विद्युत् प्रयोगं कुर्मः। उदाहरणार्थं गृहे तस्य 80 तः 85% यावत् मुख्यतया अंगारात् आगच्छति। अतः वयम् अंगारस्य अपि उपयोगं कुर्मः। ततः वयं LPG इत्यनिलस्य उपयोगेन पाकं कुर्मः। कदाचित् जनाः CNG इति अन्यानिलस्य उपयोगमपि कुर्वन्ति। अतः अन्यत् ऊर्जारूपं यत् वयं दैनन्दिनजीवने उपयुञ्ज्महे तत् अनिलरूपेण अस्ति। किमन्यत्? अत्यन्तं सम्भाव्यते यत् भवतः समीपं यत् विद्युत् आगच्छति तत् सौरशक्त्या अपि आगच्छति तथा वायुशक्त्या अपि स्यात्। अधुना देशे विश्वस्य विभिन्नेषु भागेषु च वायुशक्तेः महत्त्वपूर्णाः स्थापनाः सन्ति। अतः वायुशक्त्याः किञ्चित् परिमाणं विद्युत् आगच्छति इति अत्यन्तं सम्भाव्यते। निश्चितरूपेण जलविद्युदपि अनेकेषु देशेषु जलविद्युत् संस्थानानि भविष्यन्ति। जलविद्युत्तः अपि किञ्चित् विद्युत् आगच्छति एव। जलशक्तिः अपि। परन्तु अत्र आश्चर्यम् अस्ति। आश्चर्यं किम्? एषः आलेखः भवन्तं वैश्विक जीवाश्म इन्धनस्य उपयोगं दर्शयति। जीवाश्म इन्धनं किम्? जीवाश्मेभ्यः यत् इन्धनं निर्मितम् अभवत्, पुरातनं जैवद्रव्यं, पशवः च सर्वविधवस्तूनि च। अयम् इन्धनः अस्माकं कृते अंगारतैल अनिलरूपेण उपलभ्यते। अयम् आलेखः गत 200 वर्षेभ्यः रोचकः आलेखः अस्ति। इदं दर्शयति यत् अंगारस्य, तैलस्य, अनिलस्य च उपभोगः वर्धमानः अस्ति। विशेषतः यदा भवन्तः वर्षं 1800 पश्यन्ति तदा अंगारस्य, तैलस्य, अनिलस्य च उपभोगः शून्यम् आसीत्। 50-1800 वर्षे यः समयः पृथिव्याम् औद्योगिकक्रान्तिः आरब्धा। अंगारस्य, तैलस्य, अनिलस्य च उपभोगः किञ्चित् आरब्धः, परन्तु 1900तः 50-1900 वर्षे अभवत्। तस्य महती वृद्धिः अभवत्। परन्तु 50-1900तः परम् आलेखं पश्यन्तु। 50-1900 वर्षात् परम् अंगारस्य, तैलस्य, अनिलस्य च उपभोगः अतीव वर्धितः अस्ति। यस्मिन् सानुषु वर्धते तत् पश्यतु किल। तस्य च फलस्वरूपं जगति यत् ऊर्जा प्रयुक्ता भवति तस्य प्रायः 80-85% भागः अंगारतैल अनिल इत्येतेभ्यः आगच्छति। 80-85% यावत् ऊर्जा तदेव भवितुम् अर्हति। अतः अत्यन्तं सम्भाव्यते यत् किमपि ऊर्जा यत् भवन्तः स्वस्य दैनन्दिनजीवने उपभुङ्क्ते तस्याः ऊर्जायाः 80-85% भागः वस्तुतः अंगारात्, तैलात्, अनिलात् च आगच्छति। अतः वयम् इदानीं जानीमः यत् ऊर्जा कुतः आगच्छति। अस्माकम् ऊर्जायाः आपूर्तिः तैल, अंगार, अनिल इत्यादिभ्यः भवति। अपि च वायु, सूर्य, जल आदिभ्यः एताम् ऊर्जां कुत्र उपयुञ्ज्महे? वयम् एताम् ऊर्जाम् उद्योगेषु वस्तुसेवानाम् उत्पादनाय उपयुञ्ज्महे। वयम् एताम् ऊर्जां स्वगृहेषु उपकरणानां चालनार्थम् उपयुञ्ज्महे। परिवहनार्थम् एकस्मात् स्थानात् अन्यस्थानं प्रति गमनार्थं च उपयुञ्ज्महे। अतः कुतः ऊर्जा आगच्छति? यत्र ऊर्जा वस्तुतः उपयुज्यते। साधु मध्ये आपूर्तिपक्षतः उपभोगपक्षपर्यन्तं मध्ये ऊर्जा स्वरूपं परिवर्तयति। तथा च यदा रूपं परिवर्त्यते, उदाहरणार्थम् अंगारस्य रूपम् अंगारतः विद्युत् आधारित ऊर्जा भवति।
अतः यदा वयम् ऊर्जायाः स्रोतात् वास्तविकप्रयोगं प्रति एतत् संस्करणं कुर्मः तदा अस्मिन् परिवर्तने बहु ऊर्जा महत्वपूर्ण ऊर्जा नष्टा भवति। अतीव महत्वपूर्णम् ऊर्जायाः परिमाणम्। ऊर्जा भवतः उपयोगात् पूर्वं शतशः सहस्राणि किलोमीटर् यावत् गच्छति इति ज्ञात्वा भवन्तः आश्चर्यचकिताः भविष्यन्ति। शतशः सहस्राणि किलोमीटर् भवतः समीपागमनात् पूर्वं पेट्रोल् रूपेण वा विद्युत् रूपेण वा गैस् रूपेण वा। अतः ऊर्जा भवतः समीपम् आगमनात् पूर्वं कियत् दूरं गच्छति इति उदाहरणं पश्यामः। विद्युत् इत्यस्य उदाहरणं गृह्णीमः। अस्माकं गृहेषु, अस्माकं कार्यालयेषु, अस्माकं यन्त्रशालासु च विद्युत् कथम् आगच्छति, कियत् दूरम् आगच्छति? साधु आरम्भात् पूर्वं पृच्छामि यत् विद्युत् कथं निर्मीयते। यथा मया पूर्वम् उक्तं प्रायः 85–80% यावत् विद्युत् अङ्गारस्य उपयोगेन निर्मीयते। अङ्गारः च कुतः आगच्छति? अङ्गारः अवश्यम् अङ्गारखनिभ्यः आगच्छति। परन्तु भवतः गृहात्, भवतः कार्यालयात् वा अङ्गारखनयः कियत् दूरं सन्ति इति भवन्तः जानन्ति वा? कदाचित् शतशः किलोमीटर्, सहस्राणि किलोमीटर् वा। बहवः देशाः अङ्गारस्य आयातस्य उपरि निर्भराः सन्ति। अनेकेषु देशेषु कतिपयपुटकाः सन्ति, केषुचित् देशेषु अङ्गारः बहु अस्ति। शेषाः देशाः अङ्गारस्य आयाते आश्रिताः सन्ति। यस्मात् देशात् भवान् अङ्गारम् आयापयति सः देशः सहस्राणि किलोमीटर् दूरे, 5000 किलोमीटर्, 8000 किलोमीटर्, 10,000 किलोमीटर् दूरे भविष्यन्ति। यथा भारते प्रायः 8000–10,000 किलोमीटर् दूरे स्थितात् आस्ट्रेलिया देशात् अपि किञ्चित् अङ्गारस्य परिमाणम् आगच्छति। अस्य यात्रा अङ्गारखनिभ्यः आरभ्य रैल्यानानां साहाय्येन ततः नौकाश्रयं प्रति नौकाभिः। भवतः देशं प्रति आगमनात् पूर्वं नौकाभिः सहस्राणि किलोमीटर् पर्यन्तं यात्रा कर्तव्या भविष्यति। तथा च भवतः सर्वेषां विद्युत् स्थावराणि तटेन उपविशति। अतः ततः परं किं भवति? अङ्गारस्य विद्युत् संस्थानं प्रत्यानेतुं पुनः शतशः किलोमीटर् पर्यन्तं परिवहनस्य आवश्यकता वर्तते। अस्याः यात्रायाः शतशः किलोमीटर् ततः तत्र किं भविष्यति? अङ्गारविद्युत् संस्थाने बहवः विषयाः भविष्यन्ति। किं भविष्यति? अङ्गारस्य दहनं कर्तव्यं भविष्यति। यदा भवन्तः अङ्गारं दहन्ति तदा बाष्पः जन्यते। एतेन बाष्पेण बृहत् टर्बाइन् चालयन्ति। भवन्तः टर्बाइन् चालयन्ति। टर्बाइन् परिभ्रमणगत्या भवन्तः जनरेटर् चालयन्ति। लघु जनरेटर्स् ये भवद्भिः दृष्टानि। अङ्गारविद्युत् संस्थाने एकः बृहत् जनरेटर् उपविष्टम् अस्ति। तेन भवन्तः अतीव उच्चं वोल्टेज् जनयन्ति। भवद्भिः विद्युत् उत्पद्यते। तत्सर्वं विद्युत् संस्थाने भवति। अतः किं भविष्यति? विद्युत् संस्थाने यत् विद्युत् उत्पद्यते तस्य प्रसरणं वितरणं च आवश्यकम् अस्ति। कति किलोमीटर्? पुनः भवतः प्राप्तेः पूर्वं शतशः किलोमीटर्। न केवलं तस्य प्रसरणं शतशः सहस्राणि किलोमीटर् पर्यन्तं कर्तव्यं भवति, अपि तु अनेकेषु उपकेन्द्रेषु गन्तव्यं भवति। विद्युत् संस्थाने यत् विद्युत् उत्पद्यते तत् अतीव उच्च वोल्टेज् युक्तं वर्तते। परन्तु वयं गृहे यत् विद्युत् उपयुञ्ज्महे तत् 30–200 वोल्ट् अस्ति। यन्त्रशालासु 40–400 वोल्ट्। अतः विद्युता अनेक उपकेन्द्राणि गन्तव्यानि भवन्ति। चित्रद्वारा भवन्तः जानन्ति। उपकेन्द्रम् एतादृशं दृश्यते। अतः बहुशः विद्युत् भवतः उपयोगात् पूर्वं 6–7 उपकेन्द्राणि यावत् प्रविश्य आगच्छति। अनेकदेशेषु सर्वोच्चशक्तिः अथवा उच्चतम वोल्टेज् प्रायः 60–600 kV भवति। 65,000 वोल्ट्। ततः भवन्तः तत् प्रसारयन्ति। तथा च एकः उपकेन्द्रः अस्ति यः 660 kV 440 kV मध्ये परिवर्तयिष्यन्ति। ततः भवन्तः प्रसारयन्ति। तथा च भवन्तः तत् 220 kV मध्ये परिवर्तयितुं शक्नुवन्ति। ततः पुनः भवन्तः 110 kV मध्ये परिवर्त्य शतशः किलोमीटर् यावत् प्रसार्य ततः 110 kV तः 66 kV यावत् एतेषां सर्वेषां चरणानां परिवर्तकस्य उपयोगः भवति। अतः मध्ये बहूनि ट्रान्स्फार्मर्स् वर्तन्ते। ततः 66 kV तः 33 kV, 33 kV तः 11 kV पर्यन्तम्, 11,000 वोल्ट् तः अन्ते 230 वोल्ट्। कल्पयतु, एतावत् दूरं विद्युच्छक्त्या भवतः गृहं प्रति आगमनात् पूर्वं गन्तव्या भवति। तथा च गृहे यत् कुर्मः तस्य दुरुपयोगं कुर्मः, अतिप्रयोगं कुर्मः, दीपं व्यजनं च निष्क्रियं कर्तुं विस्मरामः। शिशिरेषु वयं यत् कुर्मः तत् अद्यापि AC इत्यस्य उपयोगं कुर्मः। तथा च वयं प्रशीतकस्य उपयोगं कुर्मः।
तत् महत् अपराधः यदि भवन्तः अङ्गारखनिभ्यः नौकायानं परिवहनं विद्युत् संस्थानेषु तस्य दहनम् उपकेन्द्रं यावत् विद्युत् यात्राम् अवगच्छन्ति परिवर्तनं कृत्वा ततः भवतः समीपम् आगच्छति इतीदं सर्वविधं ज्ञात्वापि यदि ऊर्जां विद्युत् वा अपव्ययन्ति तर्हि तत् महत् अपराधात् न्यूनं किमपि नास्ति। अन्ते विद्युत् मीटर् मार्गेण विद्युत् भवतः कृते वितरितं भवति ततः च विद्युत् प्रयोगं कर्तुं शक्नुवन्ति अतः अतीव दीर्घं दूरं तस्य उपयोगकरणे सावधानाः भवन्तु यतोहि देशः एतादृशी विद्युत् उत्पादनार्थं बहु आधारभूतसंरचनां स्थापयति तथा च राष्ट्रेण अङ्गारस्य आयातः कर्तव्यः भवति अतः अस्माभिः तस्य आयाताय बहु धनं व्ययितव्यं न केवलम् अङ्गारस्य परिणामः वायोः मण्डलस्य च प्रदूषणमपि भविष्यति तदपि क्षतिः यत् विद्युत् कारणात् यत् भवन्तः उपयुञ्जन्ते अतः विद्युत् प्रयोगं कुर्वन्तु विद्युत् दुरुपयोगं मास्तु। आशासे यत् भवान् अस्य विषयस्य अतीव उत्तमं टिप्पणीं करिष्यति ततः मम प्रियं प्रश्नं पृच्छामि इदं ज्ञात्वा किम् ऊर्जा कुतः आगच्छति इति ज्ञात्वा ऊर्जा भवतः समीपम् आगमनात् पूर्वं शतशः सहस्राणि किलोमीटर् पर्यन्तं गच्छति इति ज्ञात्वा भवतः मनसि किम् आगच्छति भवन्तः तस्य विषये सन्तोषम् अनुभवन्ति किम् यत् एतत् सहस्राणि किलोमीटर् नगरात् आगच्छति इति अथवा भवन्तः तस्य विषये दुःखम् अनुभवन्ति यत् एतत् सहस्राणि किलोमीटर् पर्यन्तम् आगच्छति इति केवलं चिन्तयन्तु केवलं मनसि किञ्चित् परिश्रमं कृत्वा चिन्तयन्तु भवतः मनसि किं वर्तते यदा भवन्तः अवगच्छन्ति यत् भवन्तः याम् ऊर्जां प्रयुञ्जन्ते तत् 100,000 किलोमीटर् द्वारा आगच्छति इति तदा भवतः मनसि किम् आगच्छति। एतत् व्याख्यानं स्पोकन् ट्युटोरियल् टीम् IIT बॉम्बे इत्यनेन अनुवादितं डब् च कृतम् अस्ति।